वन्देतं मदवारणेन्द्रवदनं मद्भागधेयाकृतिं शुण्डादण्डसुचालनेन जगतां मायान्तरायामयान् विद्राव्यप्रणतिप्रसन्नहृदयो योऽनुक्त एव स्वयं रक्षत्यन्वहमात्मनोतिविरुदं वैद्येश पुत्राभिधम्। सर्वेभ्यो नमस्काराः। श्लोकं पठामः। व्यालम्बालमृणालतन्तुभिरसौरोद्धुं समुज्जृम्भते छेत्तुं वज्रमणिं शिरीषकुसुमप्रान्तेन सन्नह्यति माधुर्यं मधुबिन्दुना रचयितुं क्षाराम्बुधेरीहते नेतुं वाञ्छति यः खलान् पथि सतां सुप्तैः सुधास्यन्दिभिः। पुनरेकवारम्। व्यालम्बालमृणालतन्तुभिरसौरोद्धुं समुज्जृम्भते छेत्तुं वज्रमणिं शिरीषकुसुमप्रान्तेन सन्नह्यति माधुर्यं मधुबिन्दुना रचयितुं क्षाराम्बुधेरीहते नेतुं वाञ्छति यः खलान् पथि सतां सुप्तैः सुधास्यन्दिभिः। पदच्छेदं कुर्मः। व्यालं बालमृणालतन्तुभिः असौ रोद्धुं समुज्जृम्भते छेत्तुं वज्रमणिं शिरीषकुसुमप्रान्तेन सन्नह्यति माधुर्यं मधुबिन्दुना रचयितुं क्षाराम्बुधेः ईहते नेतुं वाञ्छति यः खलान् पथि सतां सुप्तैः सुधास्यन्दिभिः। सुधास्यन्दिभिः इदानीं वयं पश्यामः। यः जनः यः पुरुषः खलान् दुष्टजनान् सतां पथि सन्मार्गे सज्जनानां वर्त्मनि नेतुं वाञ्छति प्रापयितुम् इच्छति तस्य विषये तादृशस्य जनस्य विषये एव अस्मिन् श्लोके उच्यते। सः जनः कीदृशः इति चेत् सोपि मूर्खतुल्यः इत्येव कवेः अभिप्रायः। यः जनः दुष्टजनान् सन्मार्गे प्रवर्तयितुम् इच्छति सोऽपि मूर्खः एव इत्येव कवेः आशयः अस्मिन् श्लोके। अस्माकं सर्वेषाम् एषा आशा उदेति। यदा कदापि वयं सत्कार्यं कुर्मः सत्कर्मणि प्रवर्तयामः द्रागेव इतरेपि जनाः तं मार्गम् अनुकुर्युः चेत् तेषाम् आनन्दाय भवति किल इति विचार्य वयं किं कुर्मः चेत् इतरान् उपदेष्टुं प्रभवामः तन्न कर्तव्यं सर्वथा त्याज्यम् इत्येव अस्मात् श्लोकात् ज्ञातव्यं। यतोहि अनर्हाणां कृते दत्तः उपदेशः अपि विफलः भवति इति कवेः आशयः। यः जनः एवं न जानाति एवं न जानन् दुष्टान् खलान् सुधास्यन्दिभिः सुप्तैः। सुधा इत्यस्य अमृतम् इत्यर्थः। सुधास्यन्दिभिः अमृतस्राविभिः सुप्तैः सुप्तैः सुभाषितैः उपदेशवचनैः। सुधास्यन्दिभिः उपदेशवचनैः इति चेत् अतिमधुरैः उपदेशवचनैः सज्जनानां पथि सन्मार्गे खलान् यः नेतुं वाञ्छति असौ सः पुरुषः तादृशः जनः कीदृशः। सः बालमृणालतन्तुभिः व्यालं रोद्धुं समुज्जृम्भते इति कविना उच्यते। बालमृणालतन्तुभिः बाल इत्यस्य अत्र टेण्डर् कोमलम् इत्यर्थः। बालमृणालं
कोमल कमलमूलः इति अर्थः कमलस्य स्टॉक इति यदुच्यते तदेव मृणाल विसादि शब्देन द्योत्यते विसम मृणालम इत्येतत् सर्वं कमलस्य स्टॉक इति यदुच्यते तदेव द्योतयति तदत्यन्तं कमलस्य मूलं कथं भवति अत्यन्तं तनु भवति स्लेंडर भवति तस्मादेव विसतन्तु तनीयसि इत्यादि नामानि ललिता सहस्रनाम स्तोत्रादिषु श्रूयन्ते विसतन्तु तनीयसि स्लेंडर देन अ स्टॉक ऑफ द लोटस विसतन्तु विस सूत्र इज वेरी वेरी स्लेंडर अस्तु विसतन्तुभिः मृणाल तन्तुभिः मृणाल सूत्रैः सह जनः व्यालं रोद्धुं समुज्रम्भते व्यालं रोद्धुं बद्धुं नियन्तुं समुज्रम्भते प्रभवति व्यालः इत्यस्य कोऽर्थः दुष्टगजः इत्यर्थः दुष्टगजः एव व्यालशब्देन उच्यते व्यालशब्दस्य बहवो अर्थाः सन्ति व्याघ्रः सर्पः क्रूरः जनः इत्यादिषु अर्थेष्वपि व्यालशब्दः उपयुज्यते परन्तु अत्र दुष्टगजार्थे उपयुज्यते दुष्टगजस्य निग्रहस्तु निशिताङ्कुशेनैव सम्भवति तादृशं तीक्ष्णाङ्कुशनिग्रहणयोग्यं दुष्टगजं कोऽपि मृणालतन्तुभिः रोद्धुं समुज्जृम्भते वा रोद्धुं प्रभवति वा विसतन्तुभिः कोऽपि बद्धुं शक्यते वा खलान् सत्पथि आनेतुं प्रयत्नः क्रियते चेत् सः प्रयत्नः अपि एतादृशः मूर्खप्रयत्नः एव भवति इत्येव आशयः अनन्तरं सः जनः पुनः कीदृशः यः दुष्टान् सन्मार्गे आनेतुं प्रभवति सः पुनः कीदृशः इति चेत् सः शिरीषकुसुमप्रान्तेन वज्रमणिं छेत्तुं सन्नह्यति शिरीषकुसुमम् अतिकोमलं श्वेतपुष्पं शिरीषकुसुमं तदतीव अतिकोमलं भवति तस्य प्रान्तेन शिरीषकुसुमस्य प्रान्तेन अग्रभागेन वज्रमणिं छेत्तुं वज्रमणिः डैमण्ड् इत्येव वज्रमणिः इत्युच्यते तादृशं वज्रमणिं शिरीषकुसुमप्रान्तेन सः छेत्तुं सन्नह्यति आयत्तः भवति तादृशः जनः अनन्तरं मधुबिन्दुना क्षाराम्बुधेः माधुर्यं रचयितुम् ईहते मधुनः बिन्दुना बिन्दु इत्यस्य लेशः इत्यर्थः वित् ड्राप् आफ् हनी मधुनः लेशेन मधुनः बिन्दुना क्षाराम्बुधेः माधुर्यं क्षाराम्बुधिः अम्बुधिः इत्यस्य जलधिः सागरम् इत्यर्थः क्षारः इत्यस्य लवणम् इत्यर्थः साल्ट् साल्टी सी साल्टी ओशन् लवणसमुद्रस्य माधुर्यं रचयितुं कोऽपि प्रभवति चेत् तं जनं वयं तस्य विषये वयं किं चिन्तयामः क्षाराम्बुधेः माधुर्यं तदपि मधुबिन्दुना मधुनः लेशेन क्षाराम्बुधेः माधुर्यं रचयितुम् ईहते वाञ्छति एतानि त्रीण्यपि कार्याणि बालमृणालतन्तुभिः व्यालरोधनं शिरीषकुसुमप्रान्तेन वज्रमणेः छेदनं मधुबिन्दुनाः क्षाराम्बुधेः माधुर्यं रचयितुं यः प्रयत्नः क्रियते एतानि त्रीण्यपि कार्याणि यथा विफलायैव भवन्ति तथैव भवति दुष्टशिक्षणप्रयत्नः इत्येव श्लोकस्यास्य तात्पर्यम् इदानीं श्लोकस्थपदान् पश्यामः बालमृणाल तन्तुः इति समस्तं पदं बालमृणालतन्तुः बालं मृणालं बालमृणालं
कोमलं मृणालम् इत्यर्थः अर्थः पूर्वमेव दृष्टः बालमृणालतन्तुः बालमृणालस्य तन्तुः सूत्रं बालमृणालतन्तुः तैः बालमृणालतन्तुभिः रोद्धुम् इति पदं पश्यामः चेत् तत्र अत्र तुमुन् इति प्रत्ययः रुध् धातोः तुमुन् प्रत्यययोजनेन निष्पन्नः शब्दः रोद्धुम् इति अनन्तरं सन्नह्यति इति पदं सन्नह्यति नः इति धातुः नः इत्यस्य धातोः टु टै टु बैण्ड् इत्यादयो अर्थाः भवन्ति उपसर्गे योजिते सति आयत्तः इत्यर्थः भवति आयत्तः सन्नह्यति इत्यस्य आयत्तः टु बी रेडी इत्यर्थः भवति उदाहरणार्थं पश्यामः चेत् युद्धाय सन्नह्यति इति उच्यते चेत् युद्धाय कोऽपि जनः आयत्तः अस्ति हि इस् रेडी फार् द बेटल् फार् युद्ध युद्धाय सन्नह्यति Somebody is preparing for the battle, ready for the battle. इति अर्थः छेदतुं सन्नह्यति छेदनं कर्तुं प्रभवति छेदनं कर्तुं आयत्तः अस्ति इत्येव अर्थः नः इत्येव धातुः अत्र अनन्तरं मधुबिन्दुना क्षाराम्बुधेः माधुर्यं कर्तुं ईहते ईह इच्छां द्योतयति अयं धातुः इच्छायाम् एव प्रयुक्तः ईहते वाञ्छति इत्यर्थः ईहते इत्यस्य श्लोकोऽयं कस्य कस्मिन् वृत्ते रचितः इति चेत् शार्दूलविक्रीडितम् इति वृत्तस्य नाम अत्र निदर्शना इत्याख्यः अलङ्कारः अत्र उपयुक्तः निदर्शना इति अलङ्कारस्य अस्य नाम यत्र निदर्शनायाः कोऽर्थः यत्र उदाहरणमाध्यमेन वाक्यार्थः द्योत्यते न तु साक्षादुच्यते तत्रैव निदर्शनालङ्कारः उपयुज्यते इति उच्यते अत्र पश्यामः चेत् यः खलान् सतां पथि नेतुं वाञ्छति सः मूर्खः इति साक्षान्नोच्यते परन्तु अन्यदृष्टान्तमाध्यमेन तस्य भावः प्रतिपादितः किल यः एवं कर्तुं वाञ्छति सः बालमृणालतन्तुभिः व्यालं रोद्धुं समुज्जृम्भते यः कोऽपि जनः बालमृणालतन्तुभिः व्यालं रोद्धुं समुज्जृम्भते चेत् सः मूर्खः तस्मात् कारणात् एवं यः करोति सोऽपि मूर्खः इति अस्माभिः एव तस्मात् अस्माभिः गृह्यते परन्तु न साक्षात् उच्यते इत्यतः अत्र निदर्शना इत्याख्यः अलङ्कारस्य उपयोगः कृतः इति वक्तुं शक्यते पुनरेकवारं श्लोकस्यास्य भावार्थं स्मरामः मधुराणि वचनानि प्रयुज्य सुधास्यन्दिभिः सूक्तैः मधुराणि वचनानि प्रयुज्य यः दुर्जनान् खलान् सत्पथि नेतुं वाञ्छति सन्मार्गे नेतुं प्रवृत्तः भवति सः मृणालादिभिः अत्यन्तं कोमलैः पदार्थैः मृणालशिरीषकुसुम इत्यादिपदार्थैः अतिकोमलैः पदार्थैः दुष्टगजबन्धनादिकं कर्तुं प्रवृत्तः मूर्खः इव लोकोपहासपात्रं भवति इत्येव भावः एवं कुर्मः चेत् वयमपि लोकोपहासपात्रं भविष्यामः इति सम्यक् स्मर्तव्यम् इत्येव श्लोकस्यास्य भावः अत्र विरमामः धन्यवादाः